ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 31 पाठः गतपाठः प्रवृत्तः। अस्मिन् 31 पाठे तत्र सर्वादौ वयं पठितवन्तः तत्र आतः इति सूत्रान्तर्गतत्वेन यद् उदाहरणं चर्चितं, यद्यपि सिजभ्यस्तविधिभ्यश्च इति सूत्रम् आतः इति च सूत्रम् इत्येतत् सूत्रद्वयमपि प्राप्तिव्याजेन प्रकृते पठितं। तत्र आदौ तावत् सिचः अभ्यस्तात् विदेश्च परस्य ङित्सम्बन्धिनः झेः जुस् स्यात् इति जुसादेशः प्राप्तः भवति झेः स्थाने बहुवचने लुङि, परन्तु तत्र नियम्यते यत् सिज्लुकि आदन्तादेव झेः जुस् स्यात् इति केन नियम्यते? आतः इत्यनेन सूत्रेण नियम्यते। तस्मात् प्रकृते जुस् इति आदेशो न भवति, अतः अभूवन् इति रूपं साधितं भवति। उगागमः तु अत्र विशेषः भवत्येव। ततश्च तत्र झिप्रत्ययः नाम अभूवन् इत्यस्य सिद्धौ ज्लि सिच् लुक् अडागमः झोन्तः इतश्च इत्यादीनि सर्वाणि कार्याणि कृत्वा अन्ते इत्यत्र संयोगान्तस्य लोपः इत्यनेन तकारस्य लोपः च भवति। ततः उगागमः भवति, अभूवन् इति रूपं सिद्धं भवति। तदनन्तरं तत्र अन्यानि अपि मध्यमपुरुषस्य उत्तमपुरुषस्य च अभूः अभूतम् अभूत अभूवम् अभूव अभूम इत्यादीनि रूपाणि साधितानि। ततः पूर्वं लुङ्लकारविधायकं यत् सूत्रद्वयम् इतोपि अस्माभिः पठितं, तत् सूत्रद्वयं पुरस्कृत्य तत्र उदाहरणानि अस्माभिः दृष्टानि। तत्र नमाङ्योगे इति सूत्रम् आदौ अत्र पठितं। नाम पूर्वं लुङ्लकारविधायकं यत् सूत्रमासीत् माङे लुङ् स्मोत्रे लङ् च, तत्र काचित् व्यवस्था नमाङ्योगे इत्यनेन दर्शिता। नाम माङ्योगे अडाटौ न भवतः इति। ततः तत्र मा भवान् भूत् इति माङः योगे भूत् इति इत्यत्र अडागमः न भवति। मास्म भवत् भूत् इत्यत्र च लङि अपि लुङि अपि च अडागमः न भवति। तदितरत् यावत् शब्दस्वरूपं वर्तते तावत्तु श्रूयते एव। तदनन्तरम् अस्माभिः लिङ्निमित्ते लृङ् क्रियातिपत्तौ इति सूत्रं तत्र पठितम्। अस्य सूत्रस्य तत्र अर्थः दृष्टः। तत्र हेतुहेतुमद्भावादिलिङ्निमित्तं तत्र भविष्यत्यर्थे लृङ् स्यात् क्रियायाः अनिष्पत्तौ गम्यमानायाम् इति तत्र अस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। तत्र हेतुहेतुमद्भावः नाम कः भवति इत्येतस्मिन् विषये विचारः कृतः। तत्र लिङ्निमित्ते नाम किमिति उच्यते, हेतुहेतुमतोर्लिङ् इति सूत्रम् आदाय अस्माभिः तत्र यद् उदाहरणद्वयम् उदाह्रियते तदुदाहरणद्वयं पुरस्कृत्य अस्माभिः विमर्शः तत्र कृतः। हेतुहेतुमद्भावः कः भवति, तत्र हेतुहेतुमतोः लिङ् च कथं भवति, नाम हेतुहेतुमतोः लिङ्निमित्तत्वं कथं भवति, तत्र
दक्षिणेन चेत् पर्यायात् शकटन्न पर्या भवेत् इत्यादीनि उदाहरणानि तत्र दृष्टानि। तत्र हेतुः नाम कारणं, हेतुमत् नाम फलम् इति एतादृशम् अर्थं पुरस्कृत्य वयं पठितवन्तः। ततः तत्र अस्माभिः अग्रे अभविष्यत्, अभविष्यताम्, अभविष्यन् इति रूपत्रयं प्रक्रियापूर्वकं सूत्राणां प्रयोगेण च लृङ् लकारस्य साधितं। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। अभविष्यतामिति ततस्तामादेशः स्यः अट् इट् गुणावादेशौ षत्वम् अभविष्यन्निति झिः स्यः अट् इट् गुणावादेशौ झोन्तः इति झेरन्तादेशः इतश्च इतीकारलोपः तकारस्य संयोगान्तलोपः षत्वम् इति एवं रीत्या तत्र इमानि तत्र नाम प्रथमपुरुषस्य उदाहरणानि दृष्टानि। तत्सम्बद्धाश्च पङ्क्तयः इमाः व्याख्यायाः गतपाठस्य अन्ते अस्माभिः अत्र स्पृष्टाः। एवञ्च अयम् अस्माकं क्रमे तत्र भुवादिप्रकरणस्य 31 पाठः सम्पन्नतां गतः। अधुना तावत् प्रकरणस्यास्य 32 पाठः अस्माकं क्रमे भवति आरब्धः। तत्र 32 अस्मिन् पाठे लृङ् लकारे भूधातोः मध्यमपुरुषस्य एकवचने किं रूपं भवति इति अस्माभिः अग्रे पठनीयम् अस्ति। मूले यद्यपि सर्वाणि रूपाणि उक्तानि एव, तत्र उक्तम् अभविष्यः, अभविष्यतम्, अभविष्यत इति मध्यमपुरुषः, अभविष्यम्, अभविष्याव, अभविष्याम इति च उत्तमपुरुषः तत्र क्रमशः साधितः। तत्र मध्यमपुरुषस्य एकवचने रूपम् अभविष्यः इति साधितम्। तत्र सिप् इति प्रत्ययः भवति। भू सिप् व्याख्यातारम् अनुसरामः। सः यथा नयन्नस्ति तथा गच्छामः। यद्यपि सरलाः इमाः प्रक्रियाः, यतोहि लृट्लकारस्य रूपसिद्धिं वयं कृत्वा अत्र प्राप्तवन्तः स्मः। तत्रत्या रूपसिद्धिः स्पष्टा चेत् अत्रत्यानां रूपाणां सिद्ध्यर्थं तु क्लेशः एव न स्यात्। अस्तु, तदनन्तरं कथयति स्यः, अर्थात् विकरणप्रत्ययः अयं भवति। कः स्यः इति? तर्हि भू स्यः सि अट् अभूस्यः सि इट् अर्थात् स्य इत्यस्य इडागमः। अभू इ स्य सि गुणः धातोः। अभो इ स्य सि, ततः अवादेशः धातोः। एवं खलु? अभव ईस्य सि इतश्च इति इकारलोपः, नाम सि इत्यस्य यः इकारः तस्य लोपः। अभव इ स्य स् षत्वं, स्य इत्यस्य यः सकारः तस्य षत्वम्। अभव इ ष्य स्, अन्ते विद्यमानस्य सकारस्य ऋत्वं विसर्गश्च। अतः कथयन्नस्ति व्याख्याता ऋत्वविसर्गौ। एवं खलु? अभविष्यः इति प्रयोगः मध्यमपुरुषस्य एकवचने सिद्धो भवति। ततः कथयति अभविष्यतम् इति। तत्र ठसः तमादेशः मध्यमपुरुषः खलु, तस्य स्थाने तम् इति आदेशः। स्यः इति विकरणप्रत्ययः, अडागमः, इडागमः, गुणावौ नाम गुणः भवति आवादेशश्च।
अवादेशश्च भवति। गुणश्च अवच गुणावौ अर्थात् एतौ आदेशौ स्तः। षत्वं च भवति। अतः प्रकृते तत्र अभविष्यतम् इति रूपं मध्यमपुरुषस्य द्विवचने सिद्धं भवति। ततः तत्र बहुवचने रूपं भवति अभविष्यता इति। समीचीनं। तत्र त इति नाम प्रत्ययः भवति थ इति। थ इत्यस्य स्थाने तदेव तस्थस्थमेव अन्तान्तन्तामः इत्यनेन त इति आदेशः भवति। अतः तत्र तदेव अभविष्यता इति रूपं भवति। अन्या प्रक्रिया तु पूर्ववत् वर्तते। नाम तदेव स्य विकरणप्रत्ययः, इडागमः, अडागमः, तत्र गुणः, अवादेशः तत्सर्वं पूर्वम्। अतः मध्यमपुरुषस्य बहुवचने अभविष्यता इति रूपं सिद्धं भवति। उत्तमपुरुषस्य एकवचनस्य तत्र क्रियापदं लिखितम् अस्ति मूले अभविष्यम् इति। तत्र कथयति व्याख्याता मिपः अम् अर्थात् भूमिप् तस्थस्थमिपान्तान्तन्तामः इत्यनेन मिपः स्थाने अम् भू अम् स्य इति विकरणप्रत्ययः भू स्य अम् अडागमः अभूस्य अम् स्य इत्यस्य इडागमः अभू ईस्य अम् गुणावादेशौ अभो एवं खलु ईस्य अम् अवादेशः अभव ईस्य अम् पूर्वरूपम् अर्थात् अभविष्य अम् अनयोः पूर्वरूपं भवति अभविष्यम् इत्येव आयाति। षत्वं च भवति अभविष्यम् इति रूपं सिद्धं भवति। षत्वं च आदेशप्रत्यययोः इत्यनेन एव इति उत्तमपुरुषस्य एकवचनं। द्विवचने तावत् तत्र अभविष्याव इति रूपं भवति। तत्र तदेव नाम भूधातोः वस् अर्थात् उत्तमपुरुषस्य द्विवचनस्य प्रसङ्गश्चेत् वसा एव तत्र आगन्तव्यं भवति। ततः कथयति स्यः अडागमः नित्यङ्गितः इत्यनेन सकारलोपः अतो दीर्घः अर्थात् अतो दीर्घो ञञ् इत्यनेन दीर्घः च भवति। अतः अभविष्याम एवं खलु षत्वम् अनन्तरं कथयन् अस्ति व्याख्याता षत्वं नाम अभविष्याम इति रूपं सिद्धं भवति। कथयति एवं मसि क्षन्तव्यः द्विवचनस्य रूपं खलु पूर्वम् अभविष्याव इति वसि परतः रूपं साधितं। बहुवचने तु अभविष्याम इति रूपम्। अत्रापि नित्यङ्गितः इत्यनेन मस् इत्यस्य यः सकारः वर्तते तस्य सकारस्य लोपः विशेषः भवति। सम्यक् अग्रे कथयति एवं मसि अभविष्याम इति रूपं साधितं खलु। ततः अग्रे कथयन् अस्ति इति लृङ् प्रक्रिया नाम एषा लृङ् लकारस्य प्रक्रिया अत्र समाप्ता भवति। तर्हि कानि रूपाणि साधितानि एकवारम् आवृत्तिं कुर्मः। अभविष्यत् अभविष्यताम् अभविष्यन् अभविष्यः अभविष्यतम् अभविष्यत अभविष्यम् अभविष्याव अभविष्याम एवम् इमानि रूपाणि लृङ् लकारे भवन्ति। एवञ्च मित्राणि भूधातोः लेट् लकारं विहाय अन्येषु सर्वेषु अपि लकारेषु कथं तत्र रूपाणि भवन्ति, का तत्र प्रक्रिया वर्तते, सा प्रक्रिया अस्माभिः सर्वा अपि पठिता। भूधातुसम्बद्धा प्रक्रिया। अस्मिन् धातौ प्रयुक्ताः नियमाः, प्रयुक्ताः विधयः, एवं खलु प्रयुक्तानि सूत्राणि प्रायशः समग्रे अपि चुरादिगणे क्षन्तव्यः समग्रे अपि तत्र समग्रायामपि दशगण्यां ततोपि अग्रे विद्यमानेषु अण्यन्ताद् आरभ्य लकारान्तार्थेषु प्रकरणेषु सर्वत्रापि अत्र प्रयुक्तानां सूत्राणां प्रयोगः अग्रे भविष्यति। अतः
उत्तमं भविष्यति यदि वयं भूधातौ पठितान् सर्वान् नियमान् सर्वाणि सूत्राणि सम्यक्तया यदि स्मरामः ससिद्धान्तञ्च यदि स्मरेम तर्हि अग्रे अग्रे विचाराणाम् अवगमने अस्माकं तत्र सरलता भविष्यति। दशगणीप्रपञ्चनम् अस्माकं सरलतया अत्र अवगतं भविष्यति, बुद्धौ प्रविष्टं भविष्यति। एषु एव अस्माभिः केचन आर्धधातुकलकाराः अपि पठिताः, सार्वधातुकलकाराः अपि पठिताः, केचन आर्धधातुकविकरणाः च पठिताः। तत्र तत्र यथा लिङ्, लिट् इति, आशीर्लिङ् इति एतल्लकारद्वयं तत्र आर्धधातुकत्वेन पठितं। तत्र सेतासील्लुलुटोः इत्यत्र तस्य यस्मिन् लकारे आगच्छति तस्य नाम तत्र एतेषां नाम स्य तास् इत्यनयोः अपि आर्धधातुकत्वं भवति। अतः आर्धधातुकत्वाश्रितानि कार्याणि तत्र भवन्ति। अन्यत्र लट्, लुट्, लृट् इत्यादिषु लट्, लुट् इत्यादिषु अन्यत्र अस्माभिः सार्वधातुकत्वमेव दृष्टम्। अतः तम् अपि विषयं वयं बुद्धौ स्थापयामः। तं विषयञ्च बुद्धौ स्थापयन्तः वयम् इदानीम् अग्रे गच्छामः। इतः अग्रे तत्र धातुपाठे यः धातुः भवति, द्वितीयः धातुः, तद्विषये वक्ष्यते। परन्तु ततः पूर्वं भूधातुसम्बद्धाः केचन नियमाः, केचन च एतत् प्रकरणसम्बन्धिनः अन्येपि विशिष्टाः केचन नियमाः सिद्धान्तमुखेन अग्रे प्रतिपाद्यमानाः सन्ति। तेषां विषये अपि वयं किञ्चित् आदौ पठिष्यामः, ततः परम् एव अग्रे सरिष्यामः। सम्यक्। तत्र यथा अस्माकं पाणिनेः धातुपाठे धातूनां क्रमः दृश्यते, वस्तुतः तद्वत् एव प्रकृते धातुपाठे अपि तत्र नाम दीक्षितस्य, भट्टोजिदीक्षितस्य क्रमे अपि धातवः तथैव स्वीकृताः वर्तन्ते। गणपाठशाः धातवः अत्र स्वीकृताः वर्तन्ते। धातूनाम् अनुसारम् अष्टाध्याय्याः सूत्राणि गृहीतानि वर्तन्ते इति विशेषः अस्ति। अतः अष्टाध्याय्याः सूत्रेषु तत्र क्रमभेदः तु भवत्येव, यदा प्रक्रियाक्रमः आश्रयणीयः। परन्तु धातुपाठक्रमस्तु अत्र धातुक्रमानुसारम् एव आश्रितः वर्तते। आदौ भुवादिगणः, तदनन्तरम् अदादिगणः इत्येवं रीत्या एव तत्रत्यः क्रमः अत्रापि आश्रितो वर्तते। एवं खलु। एवञ्च तत्र प्रथमः धातुः पठितः अभूत्, एधधातुः इति। द्वितीयः भवति, परन्तु ततः पूर्वं यथा उक्तमेव केचन सिद्धान्ताः तत्र वर्तन्ते पठनीयाः, तेऽपि पठिष्यन्ते। तर्हि ततः पूर्वं यानि रूपाणि एतावता अस्माभिः भूधातुसम्बन्धीनि साधितानि सर्वस्मिन्नपि लकारे, सकृत्तानि रूपाणि नेत्रे निमील्य वक्तुं शक्नुयामः वा इति एकवारं यत्नं कुर्मः। अतः आगच्छन्तु, मया सह आरभामहे। लट्लकारः भवति, भवतः, भवन्ति, भवसि, भवथः, भवथः, भवामि, भवाव, भवामः। लिट्लकारः बभूव, बभूव, तुः, बभूवुः, बभूव, बभूविथ, बभूवथुः, बभूव, बभूव, बभूविव, बभूविम। एवं खलु। लुट्लकारः तत्र भविता, भवितारो, भवितारः, भवितासि, भवितास्थः, भवितास्थ, भवितास्मि, भवितास्वः, भवितास्मः। एवं खलु। तदनन्तरं लृट् लकारः भविष्यति, भविष्यतः, भविष्यन्ति, भविष्यसि, भविष्यथः, भविष्यथ, भविष्यामि, भविष्यावः, भविष्यामः। तदनन्तरं लोट् लकारः भवतु, भवतात्, भवतां, भवन्तु, भव, भवतात्, भवता, भवत्,
भवतं भवता भवानि भवाव भवाम एवं खलु। तदनन्तरं लङ्लकारः अभवत् अभवताम् अभवन् अभवः अभवतम् अभव अभवता अभवम् उत्तमपुरुषे अभवम् अभवाव अभवाम इति लङ्लकारे रूपाणि भवन्ति। ततः परं तत्र लिङ्लकारः विधिलिङ्लकारः भवेत् भवेतां भवेयुः भवेः भवेतं भवेत भवेयं भवेव भवेम। सम्यक् विधिलिङ्गः अनन्तरं तत्र आशीर्लिङ्गकारोऽपि अस्माभिः पठितः। तत्र भूयात् भूयास्तां भूयासुः भूयाः भूयास्तं भूयास्त भूयासं भूयास्व भूयास्म। तदनन्तरं लुङ्लकारः पठितः नवमः। तत्र अभूत् अभूताम् अभूवन् अभूः अभूतम् अभूत अभूवम् अभूव अभूम इमानि रूपाणि लुङि पठितानि। ततः च अन्ते लृङ्लकारः पठितः अभविष्यत् अभविष्येत् अभविष्यताम् अभविष्यन् अभविष्यः अभविष्य अभविष्यत्थम् नैव अभविष्यत्तम् अभविष्यत अभविष्यम् अभविष्याव अभविष्याम। एवं रीत्या रूपाणि सर्वाणि अपि लृङ्लकारे अथवा भूधातुना सम्बद्धानि सर्वाणि रूपाणि तत्र परस्मैपदे विद्यमानस्य अस्य धातोः रूपाणि अत्र दृष्टानि। सम्यक्। अतः लटः आरभ्य लृङ्गं यावत् काचित् प्रक्रिया प्रथमः धातुः यः वर्तते तं धातुं पुरस्कृत्य अस्माभिः अत्र साधिता। समीचीनम्। इदानीम् अग्रे किम् अस्ति उच्यमानं तदस्ति द्रष्टव्यम्। अग्रे कथयति अथ प्रसङ्गादाः न सम्यक् उचितः प्रसङ्गः वर्तते। अतः अत्र अन्यस्य प्रकरणस्य कश्चन विषयः वक्तुं शक्यते यस्य अत्र प्रसङ्गः अथवा सम्बन्धः वर्तते इति कथयन् ग्रन्थकारः अथवा इति चिन्तयन् ग्रन्थकारः तत्र अग्रिमं सूत्रम् आरभते। तच्च एवं ते प्राग्धातोः इत्यस्ति। तत्र ते इति प्रथमं पदं भवति। पदमिदं तच्छब्दस्य प्रथमाविभक्तेः बहुवचनान्तं भवति। एवं खलु प्राक् इति द्वितीयं पदं भवति। त्रीणि पदानि सूत्रे वर्तन्ते। प्राक् इति द्वितीयं पदम् इदं पदम् अव्ययं भवति। एवं खलु धातोः इति च तृतीयं पदं तत्र भवति। इदं पञ्चम्यन्तं पदं भवति। सम्यक्। प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यम्। कथयति व्याख्याता गत्युपसर्गसंज्ञाः इति नाम ते इत्यस्य विवरणं गत्युपसर्गसंज्ञा इति मूले सूत्रार्थः द्रष्टव्यः। उक्तं खलु ते गत्युपसर्गसंज्ञकाः नाम ते के गत्युपसर्गसंज्ञकाः इति ते तच्छब्देन अत्र उच्यन्ते। एवं खलु कुतः अयमर्थः लभ्यते इति चेत् प्रथमाध्यायस्य चतुर्थपादस्य अयं प्रसङ्गः। तत्र विद्यमानम् अशीतितमं सूत्रमिदं भवति। ततः पूर्वम् उपसर्गाः क्रियायोगे इति सूत्रं गतिश्च इति सूत्रम् इति सूत्रद्विकमिदं पठितं भवति। सम्यक्। अतः तत्र सूत्रार्थः क्रियते ते गत्युपसर्गसंज्ञकाः धातोः प्रागेव प्रयोक्तव्याः धातोः पूर्वमेव प्रयुज्यन्ते इति। सम्यक्। तत्र कथयति प्रागेवेति इति नाम अग्रे कथयति न परतः नापि व्यवहिताः इत्यर्थः। यतोहि इदं किमर्थम् अत्र आगत्य चर्च्यमानं वर्तते यतोहि इदानीं भूधातुना सह उपसर्गस्य प्रयोगं कृत्वा अग्रे उदाहरिष्यति।
भूधातुसम्बद्धेन क्रियापदं स्वीकृत्य। किञ्च तद्व्याजेन प्रकृते काञ्चित् तिङन्ताश्रिताम् अथवा लाश्रितां णत्वव्यवस्थाम् अपि वदिष्यति। एवं खलु? अतः तत्र किं कथयति नाम अग्रे पश्यामः। न परतः नापि व्यवहिताः इत्यर्थः। नाम धातोः परतः न प्रयुज्यन्ते के गतिसंज्ञकाः उपसर्गसंज्ञकाः च। गतिसंज्ञकाः उपसर्गसंज्ञकाः च के भवन्ति एतेषां विषये अस्माभिः पूर्वं विस्तरेण पठितमस्ति। सम्यक् तत्र गतिसंज्ञकानां महत्प्रकरणमेव समासप्रकरणे पठितं। सामान्यतया च तत्र प्रादयः के भवन्ति, गतिसंज्ञकाः के भवन्ति इति संज्ञाप्रकरणे अपि अस्माभिः तत्र पठितं। सम्यक्। तर्हि तत्र अग्रे कथयति इह धातोः प्रागेव प्रयुज्यमानाः गत्युपसर्गाः स्युः इति संज्ञानियमपक्षोऽपि भाष्ये स्थितः। पूर्वं किमुक्तं? न परतः नापि व्यवहिताः इत्युक्तं। नाम यथा प्रभवति इति अस्ति, तर्हि भूधातोः पूर्वमेव प्र इति प्रयोक्तव्यः। भवति प्र इति न। अथवा व्यवहिताः नाम धातोः उपसर्गस्य च मध्ये कश्चन अन्यः स्यात्। यथा भवान् कर्तुं प्रभवति इति वाक्यम् एवं वक्तुं न शक्नुमः। भवान् प्रकर्तुं भवति, प्रभवान् कर्तुं भवति, भवति भवान् प्रकर्तुम् इत्येवं रीत्या तत्र व्यवहितत्वेन एतेषां प्रयोगः न भवति। साक्षात् अव्यवहिताः एव एते प्रयुज्यन्ते इति भावः। सम्यक्। ततः अग्रे कथयति का पङ्क्तिः? इह धातोः प्रागेव प्रयुज्यमानाः गत्युपसर्गाः स्युः। धातोः पूर्वमेव प्रयुज्यमानाः गतिः अपि च उपसर्गाः भवन्ति। नाम तदा एव एतेषां गतिसंज्ञा अथवा उपसर्गसंज्ञा भवति, यदा धातोः पूर्वं प्रयुज्यन्ते इति संज्ञानियमोऽपि भाष्ये स्थितः। इत्येवं रीत्या कश्चन संज्ञानियमः यः वर्तते सः अपि भाष्ये उक्तः अथवा स्थितो वर्तते इति भावः। सम्यक् इति अयं कश्चन विशेषः अत्र भवति। नाम ते प्राग्धातोः इति। इदानीं गतिसंज्ञकानाम् उपसर्गसंज्ञकानां चर्चां विधाय अत्र तत्सम्बन्धीनीं काञ्चित् व्यवस्थाम् अपि कथयति। आनि लोट् इति अस्ति अग्रे सूत्रम्। अस्माभिः लोट्लकारे भूधातोः मेर्निः इत्यादिसूत्रप्रवृत्त्या भवानी इति रूपं साधितमिति भवन्तः जानीमः, इति वयं जानीमः। भवन्तः अपि तत् सम्यक्तया श्रुतवन्तः सन्ति, भवतामपि मनस्सु तत् वर्तते। तस्य सम्बन्धः अत्र वर्तते। णत्वप्रकरणस्य इदं सूत्रं भवति। वयं पश्यन्तः स्मः। अष्टमाध्यायः वर्तते, चतुर्थः पादः वर्तते, तत्रापि षोडशम् इदं सूत्रं भवति। सम्यक्। तत्र आनि इति एकं पदं भवति, लोट् इति अपरं पदं भवति। व्याख्याता कथयति लोट् इति आनि इति च लुप्तषष्ठीकं पदम्। नाम पदद्वयमपि अत्र लुप्तषष्ठीकं भवति। उभयत्रापि षष्ठ्याः लोपः जातः अस्ति इति भावः। एवं खलु? वस्तुतः लोट् इति नास्ति, लोटः इति अस्ति।
आनि इति नास्ति, आनेः इति वर्तते तत्र, परन्तु लुप्तषष्ठीकं पदं वर्तते। सूत्रकारः च तथा सूत्राणां निर्देशं विभक्तिलोपपूर्वकं करोत्येव, नायं नूतनः विषयः, नूतनो वा विषयः। सम्यक् अग्रे कथयति, रसाभ्यां नोणः इति अनुवर्तते, तस्य सूत्रस्य अनुवर्तनं वर्तते। कथयति, उपसर्गादसमासेऽपि इत्यतः उपसर्गात् इत्यनुवर्तते, एवं खलु, तस्मात् उपसर्गात् इत्यस्य अनुवर्तनं भवति। तदाह उपसर्गस्थान्निमित्तात्, नाम सूत्रार्थं कथयति। वयं सूत्रार्थं द्रष्टुं शक्नुमः। मूले तत्र उक्तम्, उपसर्गस्थान्निमित्तात् परस्य, नाम अणत्वाय निमित्तद्वयं भवति खलु, रेफः शः षकारश्च, सः उपसर्गे तिष्ठेत, उपसर्गे तिष्ठतीति उपसर्गस्थं। तादृशात् निमित्तात् परस्य लोडादेशस्य, नाम लकारस्य यः आदेशः भवति, कः, नि, लकारस्य तत्र लस्य तत्र मि इति आदेशः भवति, मि इत्यस्य नि आदेशः भवति, सोऽपि आदेशः एव भवति परम्परया। नि इत्यस्य नस्य नः स्यात्, तस्य नकारस्य णः स्यात् इति भावः। व्याख्याता कथयति, रेफषकारात्मकात् इति, नाम कीदृशात् निमित्तात्, नाम सः निमित्तं किं तन्निमित्तं किं भवति, तदस्माभिः प्राक्तनप्रकरणेषु पठितं वर्तते। अतः तादृशात् रेफात् षकारात् च परतः इति भावः। अग्रे कथयति व्याख्याता, असमानपदत्वार्थ आरम्भः इत्युच्यते। नाम इदं यद् णत्वम् उच्यमानं वर्तते, तद् इतः पूर्वं, नाम तदेव रसाभ्यां णोनः समानपदे अथवा अट्कुमाङ्गं व्यवायेऽपि इति समानपदे एव णत्वार्थम् उक्तम्। अत्र असमानपदे सत्यपि, असमानपदं नाम खण्डपदं, एवं खलु, असमस्तपदं नैव, समस्तपदं खण्डपदम्, असमस्तपदम् अखण्डपदम्। अतः असमानपदत्वार्थः आरम्भः, नाम प्रकृते यत्र एकमेव पदं नास्ति, पदद्वयम् अस्ति, तत्रापि इदं णत्वं भवतु, तदर्थम् अयम् आरम्भः कृतः वर्तते इति भावः। ततः कथयति, अट्कुपाङ्गं व्यवायेऽपि इति सूत्रं णत्वप्रकरणे सर्वत्र भवति इति भाष्यम्। तत्तु नाम णत्वप्रकरणे तस्य सर्वत्र प्रवृत्तिः अस्ति एव, नाम तस्य अनुवर्तनम् अथवा सर्वत्र तस्य सम्बन्धः सर्वत्र प्रवर्तते एव। तर्हि किं रूपं किम् अस्ति, प्रभवाणी इति रूपम् अस्ति, तदेव च रूपम् अत्र अस्माभिः साधनीयं वर्तते। सम्यक्। ततः नाम प्रभवानि, भवानि इति अस्ति, तर्हि निमित्तम् अत्र क्व वर्तते, नाम सूत्रार्थः यः पठितः तस्य तत्र सङ्गतिं कुर्मः। प्र इति उपसर्गः वर्तते, उपसर्गस्थात् निमित्तात्, उपसर्गे निमित्तं किं, रेफः वर्तते, निमित्तात् परस्य लोडादेशः तत्र नि इति कृतः वर्तते, नाम लोटः आदेशः लोडादेशः, सः नि इति कृतः वर्तते, तस्य नि इत्यस्य यः नकारः वर्तते, तस्य नकारस्य स्थाने णकारः भवति। सम्यक्। प्रभवाणी इति सिद्धं भवति। मध्ये अट्कुवाङ्नुम् एते ये वर्तन्ते, ते तु तेषु सत्सु, नाम निमित्तिनोः मध्ये तेषु सत्सु अपि णत्वं भवत्येव इति अट्कुवाङ्नुं व्यवायेऽपि इत्यनेन आगत्य अत्र सूच्यते। तस्य च णत्वप्रकरणे अष्टाध्याय्यां सर्वत्र सम्बन्धः वर्तते एव इति कृत्वा अत्रापि रेफानन्तरम् अकार भकार अकार वकार आकाराणां व्यवधाने सत्यपि नि इत्यस्य नकारस्य णत्वं भवत्येव इति भावः। प्रभवाणि इति रूपं सिद्धं भवति इति अयम् अत्र कश्चन विशेषो भवति। इदानीम् अत्र वार्तिकम् एकं पठ्यते, तद् वार्तिकम् अस्माभिः द्रष्टव्यं वर्तते। तत्र वार्तिकं वर्तते एवं, व्याख्याता तत्र इङ्गितं करोति, दुरश्यत्वे इति मूले पश्यामः।
तत्र उक्तं दुरश्षत्वणत्वयोरुपसर्गत्वप्रतिषेधो वक्तव्यः इति। दुरः इति षष्ठ्यन्तं पदं भवति, षत्वणत्वयोः इति सप्तम्यन्तं पदं भवति। षत्वञ्च णत्वञ्च षत्वणत्वे तयोः षत्वणत्वयोः उपसर्गत्वप्रतिषेधः, उपसर्गत्वस्य प्रतिषेधः, उपसर्गत्वप्रतिषेधः, उपसर्गस्य भावः उपसर्गत्वं, तस्य प्रतिषेधः उपसर्गत्वप्रतिषेधः वक्तव्यः। एवं खलु? तत्र नाम वार्तिकस्य अर्थः कः तदेव व्याख्याता कथयति। षत्वणत्वयोः कर्तव्ययोः, नाम यदा षत्वं कर्तव्यं वर्तते, णत्वं कर्तव्यं वर्तते, अथवा षत्वप्रसङ्गः यत्र उपस्थितो वर्तते, णत्वप्रसङ्गो वा यत्र उपस्थितः वर्तते। दुरः नाम दुर् इति यः वर्तते, दुर् इति उपसर्गेषु परिगण्यते खलु, यदा क्रियया योगः भवति अथवा तत्र प्रादिः कश्चन अस्ति खलु दुर् इति, तस्य उपसर्गत्वं कदा भवति? यदा क्रियया योगः भवति। एवं खलु? तदेव कथयति षत्वणत्वयोः कर्तव्ययोः, नाम तत्र क्रियया योगे सत्यपि षत्वप्रसङ्गः णत्वप्रसङ्गो वा वर्तते, तदा दुरः उपसर्गत्वप्रतिषेधो वक्तव्यः। तर्हि सः दुर् उपसर्गत्वं यत् प्राप्तवान् भवति उपसर्गाः क्रियायोगे इत्यनेन, तत् उपसर्गत्वं तस्मात् अपाक्रियते, तस्य उपसर्गत्वं न भवति इति भावः। सम्यक्। तत्र किमर्थमिदं? तत्तु अनुपदमेव ज्ञास्यते। कथयति दुःस्थितिरिति। अत्र पश्यन्तु, दुर् इति वस्तुतः तत्र दुर् इति उपसर्गत्वेन तत्र तिष्ठति। स्थितिः इति स्थाधातोः क्तिन्नन्तप्रयोगः भवति। कृदन्तेषु पठिष्यते अग्रे स्थितिः इति। तत्र कथयति व्याख्याता, अत्र उपसर्गात् सुनोति सुवति सेत् सेवति इत्यादि सूत्रेण षत्वं न भवति। एवं किल? तच्च सूत्रम् अस्माभिः अग्रे पठिष्यते। अन्यथा प्रकृते षत्वे सति अनिष्टं रूपं भवति स्म वा न वा? अन्यथा उपसर्गात् सुनोति सुवति सेति स्तौति स्तौभति स्थासेनय सेधसि सिच सञ्जस्वञ्जाम् इति सूत्रं पठिष्यते अग्रे। तेन सूत्रेण प्रकृते षत्वं भवति स्म। कुतः? यतो किं तेन उच्यते? उपसर्गस्थात् निमित्तात् परस्य सस्य शः स्यात् इत्युच्यते। उपसर्गे निमित्तं किम् अस्ति? दुर् इत्यत्र रेफः यः अस्ति सः इणप्रत्याहारे अन्तर्भवति, यस्य स्थाने विसर्गः आगतो भवति। उ इत्यपि इणप्रत्याहारे तत्र अन्तर्भवति, परन्तु रेफः अत्र ग्राह्यः। तस्मात् परतः विद्यमानः स्थिति इत्यस्य यः सकारः, तस्य सकारस्य स्थाने षत्वं न भवति। अन्यथा तत्र दुष्ठितिः, नाम तत्र तकारोपि तत्र ष्टुत्वं प्राप्नुयात्। षत्वे सति दुष्टितिः, ठितिः इति न दुष्टितिः इति अनिष्टं रूपं नैव। स्थितिः थकारः अस्ति, क्षन्तव्यः थकारः अस्ति, सः ष्टुत्वेन ठकारत्वं प्राप्नुयात्। दुष्ठितिः
नाम सकार स्थितिः इत्यस्य सकारः यः वर्तते सः तु षत्वं प्राप्नुयात्, तस्य षत्वकारणेन स्थितिः इत्यत्र यः थकारः वर्तते सः थकारः अपि तत्र ष्टुत्वकारणात् ठत्वं प्राप्नुयात्, दुष्स्थितिः इति अनिष्टं रूपं लभ्येत। एवं खलु। अतः तत्र अनिष्टं रूपं लभ्येत इत्येव। ततः इदं तु उपसर्गत्वप्रतिषेधस्य एकं प्रयोजनं, नाम तदेव, नाम उपसर्गत्वमेव तस्य नाशितं यदि, अथवा तस्मात् उपसर्गत्वम् इति उपाधिः तस्य स्वीकृतः, प्रतिस्वीकृतः, दत्तः आसीत् अथवा दीयते, क्वचित् दीयते, परन्तु सर्वत्र न दीयते, तस्मात् स्वीकृतः सः उपाधिः, नाम तस्य उपसर्गत्वं नास्ति, तर्हि उपसर्गात् सुनोति सुपति इत्यादि सूत्रस्य तत्र प्रवृत्तिरेव न भवति। यतोहि तस्य कृते तु कथञ्चिदपि उपसर्गः अपेक्षितः, उपसर्गे एव निमित्तमपेक्षितं षत्वार्थम्। उपसर्गत्वमेव नास्ति तर्हि निमित्तापाये नैमित्तिकस्याप्यपायो भवति। उपसर्गत्वमेव नास्ति तर्हि किं तत्र इण, षत्वार्थम् इणकु, इण अकवर्गश्च, एतद्वयं कारणं नाम निमित्तं भवति खलु, तद्भवतु नाम, परन्तु उपसर्गत्वम् अपि अपेक्षितम्। अर्धजरति न्यायेन कार्याणि न भवन्ति, उपसर्गत्वमपि अपेक्षितम्। उपसर्गत्वे सत्येव तत्र षत्वं भविष्यति। अतः एतदर्थमेव, नाम दुःस्थितिः इत्यत्र षत्वं न भवतु, तदर्थं दुर् इत्यस्य उपसर्गत्वम् एव निवार्यते एतेन वार्तिकेन। इति तु उपसर्गत्वस्य निवारणस्य षत्वविधौ प्रयोजनम्। इदानीम् उपसर्गत्वस्य निवारणस्य तत्र णत्वविधौ प्रयोजनम्। यद्यपि षत्वं प्राप्यमाणं भवति तन्न भवतु एतदर्थम् उपसर्गत्वस्य निवारणम्, एवमेव णत्वं प्राप्यमाणं भवति तन्न भवतु एतदर्थम् उपसर्गत्वस्य निवारणम् इति भावः। तस्य किम् उदाहरणं? तस्य उदाहरणं प्रस्तूयते, दुर्भवानी इति। तत्र कथयति, अत्र आनिलोट् इति णत्वं न भवति। सद्यः एव सूत्रं पठितं खलु, आनिलोट् वा न वा? तर्हि तदेव उपसर्गस्थात् निमित्तात् परस्य लोडादेशस्य नि इत्यस्य नसिणः स्यात्, यथा प्रभवाणी इत्यत्र णत्वं विहितं। तद्वत् प्रकृतेपि दुर् इति उपसर्गः अस्ति एव खलु, क्रियया योगः वर्तते, परन्तु णत्वे कर्तव्ये तस्य उपसर्गत्वं न भवति, तस्मात् स्वीकुर्मः तस्य उपसर्गत्वमेव। अतः उपसर्गत्वमेव यदि नास्ति तर्हि आनिलोट् इत्यस्य प्रवृत्तिरेव न भवति, णत्वं न भवति। तर्हि प्रयोगः कः? दुर्भवानी इति णकाररहितः एव प्रयोगः तत्र भवति। एवं खलु इति अत्र अस्ति कश्चन विशेषः। सम्यक् आम्, इदानीं पश्यन्तु, एतावता कश्चन उपसर्गः, तस्य उपसर्गस्य अनुपसर्गत्वं सम्पादितम्। इदानीं कश्चन अग्रिमवार्तिके कः विशेषो नाम, कश्चन अनुपसर्गः वर्तते, तस्य उपसर्गत्वं सम्पादयिष्यते, प्रादिषु न पठ्यते। क्रियया योगे सति तर्हि तस्य उपसर्गत्वमपि कथं, यदि प्रादिषु सः नास्ति, प्रादिषु विद्यमानस्य एव क्रियया योगे उपसर्गत्वं भवति इत्युक्तं खलु। अन्तशब्दः, अन्तः इति शब्दः वर्तते, तद्विषये अग्रे उच्यते। अतः वार्तिकम् अस्ति किम्? अन्तःशब्दस्याङ्कि विधिणत्वेषु उपसर्गत्वं वाच्यम् इत्यस्ति। एवं खलु। तत्र वार्तिकस्य अर्थः अपि द्रष्टव्यः। आदौ पदपरिचयं प्राप्नुमः। तत्र अन्तःशब्दस्य इति एकमेव पदं वर्तते।
षष्ठ्यन्तं षष्ठीविभक्तेः एकवचनान्तं वर्तते। अङ्किविधिणत्वेषु इति द्वितीयं पदं वर्तते। किं वर्तते द्वितीयं पदम्? अङ्किविधिणत्वेषु सप्तम्यन्तमिदं पदं भवति। उपसर्गत्वम् इति प्रथमान्तं पदं भवति। वाच्यम् इत्यपि प्रथमान्तं पदं भवति। तत्र अन्तर इति शब्दः, अन्तःशब्दः अथवा अन्तः शब्दः, अन्तर इति रेफान्तम् एकं शब्दस्वरूपं तद्विषये उच्यते। अन्तः च एषः शब्दश्च अन्तःशब्दः अथवा अन्तर इति शब्दः अन्तःशब्दः, अन्तः शब्दो वा इति वा वक्तुं शक्यते। उभयतापि विसर्गस्य षत्वविधानेनापि अन्तःशब्दः इति वक्तुं शक्यते। विसर्गः तथैव अस्ति यदि तर्हि अपि अन्तः शब्दः नाम उभयतापि अत्र प्रयोगः शुद्धः। तच्च सन्धौ अस्माभिः पठितं, नाम एतादृशविचारः तत्रापि कृतः। अस्तु, अङ्किविधिणत्वेषु अस्य विग्रहः कर्तव्यः। अङ्च कीच, अङ्च किश्च, अङ्की, अङ्क्योः विधि, अङ्किविधिः, अङ्किविधिश्च णत्वञ्च, अङ्किविधिणत्वानि तेषु अङ्किविधिणत्वेषु। अत्र अङ्च किश्च अङ्की, अङ्क्योः विधिः, अङ्किविधिः, एवं खलु? आम्। इतरेतर योग गर्भ षष्ठी गर्भ इतरेतरयोगद्वन्द्वसमासः। कुतः वदामि पश्यन्तु। अङ्च किश्च अङ्की इतरेतरयोगद्वन्द्वः, अङ्क्योः विधिः अङ्किविधिः षष्ठी तत्पुरुषसमासः। तर्हि इतरेतरयोगद्वन्द्वगर्भषष्ठी तत्पुरुषसमासः आगतः खलु। अग्रे अङ्किविधिश्च एषः णत्वञ्च, अङ्किविधिणत्वानि, अङ्किविधिश्च एतत् नैव अङ्किविधिश्च णत्वञ्च, अङ्किविधिणत्वानि। वस्तुतः अङ्किविधिणत्वानि इति यदि वक्तव्यं तर्हि तु नाम प्रकृते द्वौ एव विषयौ यदि, तर्हि तु द्विवचनान्ततया इतरेतरयोगद्वन्द्वः वक्तव्यः खलु। अङ्किविधिणत्वयोः इति खलु वक्तव्यं। तर्हि अत्र अङं पृथक् कुर्मः। यद्यपि व्याख्याता तथा न, व्याख्याता तु विधिशब्दं द्वन्द्वं मत्वा उभयत्र तस्य सम्बन्धं स्थापयन्नस्ति। विधिशब्दस्य सः कथयन्नस्ति पश्यन्तु। अङ्विधौ किविधौ णत्वे च कर्तव्ये। तथा चेत् अङ्किविधिणत्वेषु इति बहुवचनत्वं कथं? कष्टं खलु। अतः अत्र अङ्च किविधिश्च णत्वञ्च इति यदि कुर्मः तर्हि तु अङ्किविधिणत्वानि तेषु अङ्किविधिणत्वेषु, एवं रीत्या तु पदस्य सङ्गतिः भवति। यदि तु अङ्किविधिश्च णत्वञ्च तर्हि तु अङ्किविधिणत्वे तयोः अङ्किविधिणत्वयोः इति खलु वक्तव्यम्। अतः विधि इत्यस्य सम्बन्धः कि इत्यनेन सह एव स्थापनीयः, परन्तु व्याख्याता तथा न कुर्वन्नस्ति। सः अङ् इत्यनेनापि स्थापयन्नस्ति। यद्यपि स्थापिते सति अपायो नास्ति, परन्तु बहुत्वं कथं प्रतिपादनीयम् इत्यस्ति विषयः। यदि अङ्किविधिश्च णत्वञ्च इति एवं रीत्या इतरेतरयोगद्वन्द्वः उच्येत तर्हि अङ्किविधिणत्वानि तेषु अङ्किविधिणत्वेषु इति न भवेत्। अङ्किविधिणत्वे तयोः अङ्किविधिणत्वयोः इति खलु वक्तव्यम्। एवं खलु। अतः विधि इत्यस्य सम्बन्धः अत्र कि इत्यनेन सह एव
इति अहं चिन्तयामि। अन्यः विशेषस्तु भवद्भिः सुधीभिः श्रोतृभिः नूनमेव विचारयिष्यते। अस्तु, अत्र अयं विवादः महान् विषयः नास्ति। विषयस्तु अस्ति वार्तिकस्य अर्थः कः तदवगन्तव्यं। व्याख्यातारं पश्यन्तु। अङ्विधौ किविधौ णत्वे च कर्तव्ये। नाम अङ्विधिः यः वर्तते, किविधिः नाम अङ् प्रत्ययस्य विधानम् इत्यर्थः। अङ्विधिः किविधिः नाम कि इति प्रत्ययस्य विधानं किविधिः इत्यर्थः। णत्वे च कर्तव्यं नाम णत्वं च यदा कर्तव्यं भवति तदा अन्तर् इत्यस्य उपसर्गत्वम् इत्यर्थः। नाम अन्तर् इति यद् भवति तस्य उपसर्गत्वं वक्तव्यम् अथवा उपसर्गत्वं भवति इति अर्थः अन्तर् इति शब्दस्य। पश्यन्तु, अन्तर् इति प्रादिषु न पठितः, न दृश्यते वा न वा? किञ्च प्रादिषु एव नास्ति तर्हि स्यात् नाम क्रियया योगः तस्य, तथापि उपसर्गत्वं तु न भवति। परन्तु प्रकृते एषु विधिषु कर्तव्येषु तस्य उपसर्गत्वम् उच्यते। तत्र प्रयोजनमस्ति। किम् अस्ति तत्तु अनुपदमेव अग्रे स्फुटीभविष्यति। एवं खलु? तदेव कथयन्नस्ति प्रादित्वाभावात् अप्राप्ते वचनम् इति। प्रादिषु इदं नान्तर्भवति, अतः उपसर्गत्वं प्रकृतविधिषु णत्वे च प्रकृतविध्योः णत्वे च कर्तव्ये उपसर्गत्वं न प्राप्तं भवति। अतः अप्राप्ते इदं वचनं वार्तिकवचनं क्रियते इति भावः। सम्यक्। तत्र क्रमशः अग्रे उदाह्रियते। आदौ तावत् अङ्विधेः उदाहरणं प्रस्तूयते। किमस्ति? अन्तर्धा इत्यस्ति। कस्तत्र विशेषः? कथयति स्त्रियाम् इत्यधिकारे धा धातोः आतश्चोपसर्गे इति अङ्। सूत्रमस्ति एकं। किम्? आतश्चोपसर्गे किं तेन कथ्यते? आकारान्ताद् धातोः स्त्रियाम् अङ् इति प्रत्ययः भवति यदि उपसर्गः कश्चन तत्र उपपदभूतः भवति। अथवा सरलतया कथयामि, कस्माच्चित् उपसर्गात् परतः आकारान्तः धातुः अपेक्षितः, तस्मात् अङ् इति प्रत्ययः स्त्रियां भवति, स्त्रीत्वविवक्षायां भवति। एवं खलु? ततः टाप् भवति। अत्र का स्थितिः भवति? अन्तर्धा इत्यत्र अन्तर् इति आदौ भवति उपपदत्वेन, ततः धा धातुः भवति, ततः अङ् इति कृतप्रत्ययः भवति। सम्यक्। अन्तर्धा धा इत्यत्र यः आकारः भवति तस्य लोपः भवति। आतो लोप इति च। एवं खलु? अतः तत्र अन्तर्ध अन्तर्ध। ततः स्त्रीत्वविवक्षायां नाम स्त्रीत्वे तत्र टाप् भवति। अन्तर्ध अन्तर्धा इति रूपं सिद्धं भवति स्त्रीलिङ्गे। एतस्मिन् विषये आतश्चोपसर्गे इत्यत्र इतोपि विस्तरेण पठिष्यते। आपत्तिः का? नाम अत्र नाम विप्रतिपत्तिः का इति चेत्, अन्तर् इति उपसर्गः नास्ति, अतः आतश्चोपसर्गे इत्यनेन सूत्रेण अङ् प्रत्ययः कथं वा विधातुं शक्यः? वा न वा? इति चेत् एतेन वार्तिकेन अन्तःशब्दस्य आङ्किविधिः णत्वेषु उपसर्गत्वं वाच्यम् अङ्विधौ नाम अङ्विधिः अत्र अस्ति। यतोहि आतश्चोपसर्ग इत्यनेन अङ् प्रत्ययः विधीयते, अतः अङ्विधिः अत्र वर्तते। अङ्विधौ गम्यमाने अत्र अन्तर् इत्यस्य उपसर्गत्वम् उच्यते। तर्हि पश्यन्तु, क्वचित् उपसर्गः यः नास्ति सः अपि उपसर्गत्वं गृह्णाति इति विशेषः। सम्यक्। ततः कथयति
आम् तर्हि अङ्विधौ अस्य अन्तर् इत्यस्य उपसर्गत्वस्य प्रयोजनं दृष्टम्। इदानीं द्वितीयः विधिः कः परिगणितः वार्तिके इति चेत् कि विधिः। अयं कि इत्यपि एकः प्रत्ययः भवति। सम्यक्। अतः तत्र उच्यते अन्तर्धिरिति इति उदाहरणं प्रस्तूयते। कथयति उपसर्गे घोः किः एवं खलु। नाम प्रकृते अन्तर् इति उपपदे सति अथवा उपसर्गे सति घु संज्ञकात् धातोः कि प्रत्ययः भवति भावे। उदधिः समाधिः इत्यादिषु यथा उद् सम् इति उपसर्गाः भवन्ति खलु, अतः धा इत्यस्मात् कि प्रत्ययः भवति। कि इत्यस्य इ अवशिष्यते। तर्हि अन्तर् धा इ। धा इत्यस्य आकारस्य लोपः भवति, आतो लोप इति च। अन्तर्ध इ कि इत्यस्य इ अवशिष्यते, अतः अन्तर्ध इ अन्तर्धि। ततः सुप्रत्ययः सस्य ऋत्वविसर्गे सति अन्तर्धिः इति प्रयोगः सिद्धः भवति। इदानीम् अत्र कि प्रत्ययः न स्यात्। कुतः? अन्तर् इति तु उपसर्गः नास्ति। तथापि प्रकृतवार्तिकेन अन्तर् इत्यस्य उपसर्गत्वं प्रतिपाद्यते। वार्तिकेन अस्य उपसर्गत्वं प्रतिपाद्यते इति कृत्वा तत्र प्रकृते उपसर्गे घोः किः इत्यस्य सूत्रस्य प्रवृत्त्यर्थं क्लेशः एव नास्ति। अतः अन्तर्धिः इति रूपं सिद्धं भवति। इदानीं णत्वप्रसङ्गे अस्य उपसर्गत्वस्य किं प्रयोजनं तत्र कथयति अन्तर्भवाणी इति कथयति। आनिलोट् इति णत्वं नाम अन्तर् इति उपपदपूर्वकात् भूधातोः लोटि उत्तमपुरुषस्य एकवचने भवानि इति रूपं भवति। एवं किल। अतः तत्र अन्तर्भवानि इत्यवस्थायाम् आनिलोट् इत्यनेन णत्वं न भवेत्। कुतः? यतोहि अन्तर् इति उपसर्गः नास्ति। अस्य उपसर्गत्वं सम्पन्नं भवतु अथवा सम्पादितं भवतु अतः कृत्वा एव तत्र अन्तःशब्दस्य आङ्किविधिः णत्वेषु नाम णत्वे कर्तव्ये अपि उपसर्गत्वं वाच्यं तस्य उपसर्गत्वं तत्र उच्यते इति। सम्यक्। अतः उपसर्गत्वं यदा आयातं तर्हि उपसर्गे अत्र निमित्तं रेफः तु अस्ति एव। अतः आनिलोट् इत्यस्य तत्र प्रवृत्तिः भवति इति कृत्वा क्षन्तव्यः अन्तर्भवाणि इत्यत्र णत्वमपि स्फुटतया श्रूयते एव। अतः अन्तर्भवाणि इति रूपं सिद्धं भवति। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रे अत्र सूत्रम् अस्माभिः पठनीयं वर्तते। णत्वविषयकमेव सूत्रम् इतोपि अग्रे पठनीयं वर्तते। तत्सूत्रान्तर्गतत्वेनापि प्रणिभवति विकल्पेन णत्वं पठनीयं वर्तते। अतः तस्य सूत्रस्य आरम्भं कुर्मः। सूत्रं भवति एवं। शेषे विभाषा कखादावशान्त उपदेशे इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। शेषे इति सप्तम्यन्तं पदं भवति। ततः विभाषा इति प्रथमान्तं पदं भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। आकाखादौ इति सप्तम्यन्तं पदं भवति। सप्तमीविभक्तेः एकवचनान्तं भवति। ततश्च उपदेशे इत्यपि सप्तम्यन्तं पदं भवति। आहत्य शेषे विभाषा अकखादौ अशान्ते उपदेशे इमानि पञ्चपदानि अस्मिन् सूत्रे भवन्ति। एतेषां विषये
नाम अत्र कः विग्रहः भवति इत्यादिकं सर्वं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुहादिप्रकरणस्य अस्य अस्माकं क्रमे एषः 32 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।